भूतो भगवाभूतं भगवन्तं अभिमानी स्वाखातो भगवता धर्मो धर्मं नमः स्म सुपतिपन्नो भगवतो Samma Samm Buddha Namo Tassa Bhagavato Rajato. Samma Samm Namo Tassa Bhagavato Samma. रणं गच्छयान्ति भोद्रं शरणं गच्छ द्वितीयान्ति शरणं गच्छ तृतीयान्ति सङ्गं शरणं गच्छ कृ

पदं समाधियामि सुरामिरय मज्ज प्रमादथा रमणि समादियामि श्रीकाल भोजना विरमणि शिकापदं समाधियामि न पदम् समापयामि मा गन्धविनेप धारण मण्डना विभूषण वीरमणि सिकापदम् समारयामि पूजा सेना मा सेना वीरमणि पूजयामी तमोरुदम् सुगन्धिकाय वदनम् अनन्तगुणगन्दिन सुगन्धिना गङ्गेन पूजयामि तथा गतम् गोदगम्मा च गङ्गा सुगतसनुगा धातु धातुगे लङ्काय दम्बुरीते चिरसपुरवरे नागलोके सूते बिन्दे सकलदशलि चेते सलो माविधातु वन्दे सपेति बृदंग सबलतनुजङ्गो चेतियं नमामि वन्दामि चेति सादं से सुपतिशितं शाररिकदातु मा गोधिभूतरूपम्

हं समासं बुद्ध विद्याचरणसम्पन्नो सुगतो लोकविदु अनुत्तरीसम्म सारथि सत्ता देवमनुष्कानं बुद्धो भगवाति बुद्धं जीवितपर्यन्तं यावनिपानं शरणम् भगवता दम् सन्धिष्ठिको अकालिको यैपासिकोपनायिको भचदं वेदित को विनो दम्मीतपर्यन्तं यावुनिपानं सर्वं गच्छामि सुपटिपन्नो भगवतो सावकसङ्गो उजपटिपन्नो भगवतो सावकसङ्गो न्नो भगवतो सावक सङ्गो स्वामिति पटि पन्नो भगवतो सावक सङ्गो यदिसत्तारि पुरिषयुगानि अर्थपुरी स भगवतो सा

धायि माय पणिपाति या धरा व्यानि मरणमः परिमोच सामि किमिनापूयतमेन मामे बालसमागम सतं समागमो तु याव निर्त्या देवो वसन्तु कालेन सत्सम्पत्ति हेतु इतो भवतु लोको च ो लोको वन्तु सुचीसदा लो वन्तु सुचीसदा लो वं तु जिदुरयानं देवरूपं सुदेव निमन च कुङ्गविरगो सन्दौरवर्णं सुखाय कवयचेतनिभकामं सुरतदङ्गं सुम विरतराज्यं सुजतमेतं भीमरावंसरामि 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 दिव्यप्रवरात्म तु मे साधुम तु मे आद्यपुरभूषण जनौ दार भगवन्त हन्त करा भक्ताय प्रौदार सङ्गरी शास्त्रगरिता करि कापलारि गुरी रुद्ररूप राष्ट्रघटनाकृती शोभतिना मारति मामनो गोलकी स्वार्थस